ॐ करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमालाविभूषितां सद्यश्छिन्नशिरःखड्गवामाधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्ध्वपाणिकां कण्ठावसक्तमुण्डालीगलदुरुधिरचर्चितां कर्णावतंसदानीतशवयुगमभयानकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालीगलदुरुधिरचर्चितां कर्णावतंसदानीतशवयुगमभयानकां घोरदंष्ट्रां करालास्यां पीनोन्नतपयोधराम् हसनमुखीं रक्तद्वयगलदरक्तधारा विस्फुरिताननां घोररावाङ्महारौद्रीं श्मशानालयवासिनीं बालार्कमण्डलाकारलोचनत्रितयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चयां नवरूपमहादेव हृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षु समन्वितान् महाकालेन च समं विपरीतरतात्।